आशु गरुड आशुगरुडमन्त्र गरुडमन्त्र अस्य श्री आशुगरुडस्तोत्रमहामन्त्रस्य शङ्कऋषिं अनिष्टब् चन्दं श्रीम् अशु आशुधा आशुधाक्षुदेवदा गांभीजं शक्ति आशु घुं शक्तिघुं कीलकं मम आशु आशुगरुडप्रत्यर्थे जबे विनियोघीम तर्जनेभ्यां नम घूम मध्यमभ्यां नमः गाव अनामिगभ्यां नमः घम अनु अङ्गुष्टभ्यां नमः गौकनिष्ठिकाभ्यां नमः घ करतलकरपृष्ठभ्यां नमः गं ज्ञानाय हृदयाय नमः घीं ऐश्वर्याय शिरसे स्वाहा गुं शक्त ए शिखायै वशाट् वलाय कवचाय हुं गौ एतेजस् ए नेत्रत्रयाय वशाट् घ वश् वयस्य अस्त्रायः फट् भूर्भुवत्स्वरोमि दिग्भन्ध्यानम् अजानस्तोत्पहा महामाप्रभा मम लहिं अं नस् नस्मधाकर्ण भां कुम भ्रमरकुल् कुलामिवश्यामलम् मुर्धनकेशसं ब्रह्माण्डं व्याप्तं देहं भुजमिहं प्रवर् प्रवरभूमि भूषिताङ्गं पिण् पिण्डाक्षं तक्षर्यं द्रंष्टं वरादभयद्वयं लक्षमूर्घं नमामि ॐ नमो भगवते श्री अशुगरुडाय गरुढाय महागरुढाय समस्त समस्त समस्ताण्ड वहि स्रौलोक्यनाखया नाग शो तीर्थ्याय पक्षिराजाय विष्णुवाहनाय वाहनाय सर्वा संहर संहर मां मर, मर्धय मर्धय मोढय मोढय त्रोढय त्रोडय भ्र भ्रमय भ्रमय मूर्च मूर्च आगच्छ आगच्छ आवेशाय अवशाय आव, शीघ्रं शीघ्रं समस्तभूत् समस्तभूत् भूतवेतालान्ताश्रयं नाश्रय परमन्त्रं परहोम पराजपं परशून्य परशुद्रं चेदय चेदय स्वविधा मन्त्रं प्रकटय प्रकटय ॐ नमो भगवते आशुगरुढाय सर् स्वर्णपक्षाय विनाधस्य मोचनाय कशाय, कषाय कषायपानान्तवर्धनाय सर्पशत्रो निवारणाय ॐ हव हव दह दह ॐ भज फच हन हन दह दह, दह सर्व सर्पन्ते भक्षय भक्षय सर्वविषान्तराय नाशय नाश्य ॐ फट् स्वाहा घाम् अङ्गुष्टभ्यां नमः गेम् तर्जनभ्यां नमः घुं मध्यमाभ्यां नम घाव अनामिकभ्यां नम घाव कनिष्ठिकभ्यां नम घ करतलकरपृष्टभ्यां नमः घां ज्ञानाय हृदयाय नमः घें ऐश्वर्याय शिरसे स्वाहा गुं शक्त एशिखाय वशाट् घौः भलाय कवचाय हुं घौः तेजसे नेत्राभ्यां वशाट् घ विर्याय अस्त्राय फट् भूं भूर्भुवत्सरोम् इति दिग्बन्धां गरुडमन्त्रं समाप्तम् आशुगरुडमन्त्रम् अस्य श्री आशुगरुडमन्त्रस्यं शङ्करऋषि जगधिष्ठन्दाम् आशुगरुडदेवता घं बीजं स्वाहाशक्तिं सर्वविषाहरणं विनियोग्यां गमित्यादिषडङ्घन्यासां ध्यानम् अजानेस्तभां हेमप्रभा प्रभमालाहिं प्रख्यामनाहितास्तमात् अखा अखण्ड कुङ्कुमाभभ्रमरकुलाभीष्व मालम् ब्रह्माण्ड व्याप्तो देहं द्विज महिप्रभैर्भूषिताङ्घां पिङ्गाक्षं तिक्ष्णं द्रंष्ठां वराधवम् तक्षार्धमुर्घं नमामिं मन्त्रम् ॐ श्रीं गरुडाय महागरुडाय समस्ताण्ढधवहिस्त्रलोकय नायकाय नागशोनिध दिघदण्ढाय ॐ पक्षिराजाय विष्णुवाहनाय सर्प सर्प संहर मठ मठ मर्दय मर्धय मोठय मोठय लोप्य लोप्य त्राडय त्राडय भ्रमय भ्रमय मुच्छय मुच्छय आकर्ष्य आकर्ष्य आगच्छ आगच्छ आवेशय आवेश्य सिद्धय सिद्धय शि शिद्रं शिद्रं समस्तभूतवेतालानां नाश्य नाश्य सर्वगृहान् नाश्य नाश्य सर्वशत्रून् विन्द्र विन्द्रवय विन्द्रवय सर्वदुष्टानां विनाशय विनाशय सर् सर्वं सर्वविशं नाशय नाशय स्वाहा ॐ श्रीं गरुडाय महागरुडाय सप्तमण्ढ मण्ढदविह्रीस्रौ लोकेय नायकाय नागश्विनोधिं दिग् दिगन्धडाय ॐ पक्षिराजाय विष्णुवाहनाय सर्प सर्प संहर संहर मठ मठ मर्जय मर्जय मोठया मोठया लोपय लोप्य ड़य मो भ्रोमय ब्रोमय मुज्जय मुज्जय आकर्ष आकर्ष आगच्छ आगच्छ आवेश आवेश सिद्धय सिद्धय शीघ्र शीघ्र समस्त भूतवेताल आन नाश्य नाश्य सर्वग्रहान नाश्य सर्वशत्रुन विध्रम विद्रमय सर्वदुष्टानां विनाश्य विनाश्य सर्वविश्वं नाश्य नाश्य स्वाहा ॐ श्रीं गरुडाय महागरुडाय महासप्तघण्डावक्रेसृगाय नायकाय नागशोनिधे दिग् दिगन्धडाय ॐ पक्षिराजाय विष्णुवाहनाय सर्प सर्प संहर संहर मठ मठ मर्दय मर्दय मोढय मोढय लोपय लोपय त्राडय त्राडय भ्रमय भ्रमय आकर्षय आकर्षय आगच्छ आगच्छ अवेशा आवेशय सिद्धय सिद्धय शीघ्रं शीघ्रं समाप्तं भूतवेताल आनं नाश्य नाश्य सर्वग्रहान् नाश्य नाश्य सर्वशत्रून् विध्रवाय विध्रवाय सर्वदुष्टानं विनाशाय विनाशाय सर्वविंशं नाशय नाश्य स्वाहा ॐ श्रीं गरुडाय महागरुडाय समप्त समस्ताण्ढदर्विहे स्रौलोकय नाश् नायकाय नागशोणितं दिगन्धराय ॐ पक्षिराजाय विष्णुवाहनाय सर्पसर्पसंहर सर्प, संहर संहर मठ मठ, मठ मर्दय मर्दय मोढय मोढय लोपय लोपय त्राड़य, त्राडय त्राडय भ्रमय भ्रमय मुच्छय मुच्छय आकर्षय आकर्षय आगच्छाधिम् आगच्छाधि आवेशय आवेश्य शीघ्रय शीघ्रय समस्त समस्तभूतवेतालां नाशय नाश्य सर्वग्रहान् नाशय नाशय सर्वशत्रूणां विध्रव विद्रवय सर्वदृष्टानां विनाश्य विनाश्य सर्ववंशं नाशय नाश्य स्वाहा ॐ श्रीं गरुडाय महागरुडाय समस्ताण्डधा वि वक्रेश्रौ लो लोहयनायकाय नागशोणदिग्बन्धराय ॐ पक्षिराजाय विष्णुवाहनाय सर्पसर्पसंहरसंहर सर्प संहर संहर मढ मढ मर्धय मर्दय मोढय मौढय लोपय लोप्य त्राडय त्राढय भ्रमय भ्रमय मुच्चय मुच्चय आगच्छ आगच्छागच्छ आवेशाय आवेशाय सिद्धय सिद्धय श्रद्धिं सम समस्त भूतवेतालानां नाशय नाशय सर्वग्रहाणां नाशय नाशय सर्वशत्रूणां विध्रव विध्रवय सर्वदुष्टानां विनाशय विनाशय सर्वविषं अं नाश्य नाशय स्वाहा इति षष्ठं सन्तोर्णं सन्तमन्त्रं विषहरणं भूतनिग्रहं प्रधानक्ष ददाश्रं सहस्रं जपं गुरुपदेष्टान् तिलनैलौ शाधां षं होमं पूर्वक्थवत् श्रीधारुणसप्तकम् अथ धारुणसप्तकं वन्दे गरुडपदामवष्टमन मन गोचरं रक्तं शुक्लं प्रभामिश्रमातगयं भैभैरवं भाय, मह अस्य श्रीदारुणसप्तकमालामन्त्रस्यं श्री सदाशिवर श्री श्रीपङ्क्तिश्चन्दां श्रीशरभोदेवतां मम वैरीं विनाशार्तें जबे विनियोगां ईश्वर उवाचां कोपद्रगास्ते नियानिढ नियार्ताढिरपरिचरात्थरभार प्रभोत् ज्वाला ज्वालामोलाग्रथा स्या तस्या रदनुशालभं त्वमाहं सालुवेशां यजेतत्पदात् पदं प्राणाहृति मनसं देष्ठं मां य क्रियाभिस्थय प्राणप्रयां परं शिवं भवत् शूलभिन्नस्यां तृनिर् शम्भोद्वृद्धस्थकुत क्रोदक्षथा रिपु रिपु ह निन्त्रस्रवैलवैलधैव पीत्वा पित्वां दीर्घदशां दिशां विसर्धनाक्षरं मुखा मुख्यां गर्जन्तं क्षिप्र क्षिप्रवेघां निखिलजयखराभिघरां खेल लोला स संत्रस्तं ब्रह्मदेवां शरभघापदे त्राहि न सालुवेष्टां सर्वेधा भयहरं त्वस्थरूपं शरणं याञ्च त्वमामेधं परिगरं सहितदोष्टमां यक्रियाभिं श्रीशम्भोत्मकरभ्यस्थिता ठिनदातवक्षस्थलस्य प्राणां प्रेदशाधु ग्रहणपरिभव क्रोशापूर्वं प्रयन्तुं देशेक्षया यत्त्वां वद कमलध्यानं निधुग् कृत्याकृत्यैर्विमुक्त विहाग कूत कुलप कुलपथे कलयावधमूर्ध तुर्णं त्वबधां पथं प्रभूथ परशूनां तुडं कडिं कृताङ्घां सदेशीं यतु यथुयाभ्यां पुर पुराधिकक्षं कालं पाशाग्रवद्र भीमश्रीशालुवेश्यप्रण ताभयहरप्राण जिह्रोमृधानां याञ्चेऽहं च त्यां गर् गर्वपाशमानं वाञ्छिता वाञ्छितस्वेच्छय बुद्ध बुद्धिं मूर्तिं त्वम त्वमे वा त्वमे वा, वाशुत्वदन्त्रयाष्टकनखाविधलाहीन जिह्रोद जिह्वोदरस्य प्राणोत्क्रमात्प्रयाणां प्रधालितं हृदयं ्यायुरलभायं ताम्रघं श्रींशु शूलते शूलते करग्रस्थितां मुसला मुसलाघावर्तवधाभिं दधा दतादयाता यथारि यथारिं यत्वदित विदढनधुरं रक्त च रक्त च ढार्धिमं संहृष्टावयो धनेज्य दन, मञ्झिलं सुरघा नाश्चान्तु नाना भूतवेतालपुगां पिबतु तथाङ्गिलं प्रे प्रेत चिन्तप्रमावहो हेलाग्रमुक्तप्रकटिता विनामञ्च कोधण्ड मुक्थौ मुक्थौ भर्णधे व्याङ्घनैक क्षीणा कोलाहलास्य तस्य प्राणावसान परशरभारि पौर्यत्वाधिञ्जप्रभा भै वैस्तुर्ण पशयमीं ये मां परिहा परिह परिहासति सधा त्वधि मध्या तहेतो इति निशीं प्रयथ सनिसामिष यम बुकां शिवा भवा मनुस्मरत् प्रतिदिनं दशवारं दिनत्रयं जपति निग्रहाधारुणा सप्तघं इति गृहां महाबीजं परं रिपुनाशनं भानुवारं समारम्भ मङ्गलां जभेत् सुन् सु... सुधे इति श्रीमद्करा प्रभयरवस्तोत्रं प्रत्यक्ष प्रत्यक्षासिद्धप्रेवं नृसिंहकृतं शरभोस्तुतिं समाप्तः श्रीधारुणासप्तकं प्रयोगात्मकं श्रीघणेशयनमा प्रयोगात्मकम् अध सङ्कल्पम् अधमुखे मासिम् अमुके पक्षमुखं तिथौ यथा नाम गोत्रौ अमुखकार्यं सिद्धर्थमुखं दौवातगां गं मन्त्रस्यामुखसंख्यां जबां दरयामियत्तकरले ॐ अस्य श्रीधारुणसप्तगं स्तोत्रं महामन्त्रस्य वामधे वर्षि जगतिश्चन्दां शरभ शालुवकालाङ्गिणीं रुद्रे देवता घम्बीजं ह्रीं शक्ति हों फट् कीलखां मम ये ते प्रतिकूलकारिण्यें तोषां फला पलायान्त्यैं दारूण सप्तखमह कश्येम अथ खरयास ओं ह्रा घा अंगुष्टभ्या ओं ह्रीं खी तर्जनीभ्या मध्यम भ्या ओं हो खाऊ अनाकभ्यां हाँ खाऊ ओम होम ख अदध्यान चन्द्रकार्घे निगृष्टें कुलेशवर नागश्चञ्चलौत्युग्रज्ज्वल काल् काले दुर्गां च पक्षौ हृदय जढराघ्ने भैरवे वटवाघ्ने अरु ऊरुस्थ्यौरुस्थ्यौ व्याधिमुमूर्त्युं शरभ वरघाक्षाङ्घवधातिवेघ संहर्ते सर्वशत्रोत्स जयधि शरभ शालुव पक्षिराज ईश्वर उवाज ॐ खें खां द्रां द्रां हं ह्रां फट् हाराय शरभ कालाङ्घि कालाङ्गिनरुद्ध्राय पक्षिराजाय हुं फट् स्वाहां ह्रीं धें खीं वं खें धं खं तममुखनाम् आनं शत्रुनाशय ॐ श्लें श्लें पशु हुं फट् द्रुण एवां हुं फट् थ शीघ्रं नाशय स्वाहा सर्वज्ञ ॐ ह्रीं खें खां फ द्रुणे हुं फट् कोप्यग्रेघस्तें नृत्यान्तगिलं परिचरात्थभ्रमरं प्रभूत ज्वालामालग्रघां स्मरन्ततो तनु सकलं त्वमहं शालुवेषां याञ्चे त्ववत्पादपद्मां प्रणि प्रणिहितमनस्सोद्धेष्टमां या क्रियाभिं तस्य प्राण प्र प्रयाणं परं शिवभक्तं शूलीभिन्नस्यां तुर्नमम् ॐ नमो भगवते वढवालानं भैरवाय ज्वालज्ज्वालवैरेकुलं दह बर्मा बर्मा ठा ठा सर्वशत्रों मचाड़ना कर्म कर्म हम फट स्वाहा ओम क्रीं केम केम फम दुर्नाएं हम फट ओम खेम काम द्राम द्राम खाम हम फट सर्वशत्रों सम्हारना आय शरबा शालवाय गालग्रेना रुद्राय बक्षराजाया हम फट स्वाहा ओम क्रीम धेम केम वम किं धम खाम तम मुख नाम शत्रुनाश्रय ॐ श्लें पशु हुं फट् द्रोणयेभ हुं फट् थिद्रं नाश्रय स्वाहा सर्वज्ञ ॐ ह्रीं खां खें फ् दृणे हुं फट् शम्भोधवाधस्त्यां कुन्त क्षदा रिपो हृदयाथीं स्रवालहि त्वैधं पं पित्त्वाथिं दिर्धनं देक्ष् देशे दिशेम् पञ्चस्त्वराधर्णक्षण्ढमुडयां गर्जन्तौं क्षिप्रवेधा निखिल जयखारभिघारं खेल लोल संत्रस्तां ब्रह्म देवः शरभ खावधे त्रहि त्राहिणें शालुवेशां ॐ नमो भगवते वढवानालं भैरवायज्ज्वलज्ज्वल वायरे कोलम दह दह वर्म वर्म ठाठ सर्व शत्रु मुच्छार्णम कुरुम खुरम होम फट् स्वाहा ओम क्रीं खेम खेम फट धृने होम फट ओम खेम खाम द्राम द्राम ह्राम ह्राम फट सर्वशत्रुम शत्रुम संहारनाय शरब शालवाय कालांघिने मृद्राय पक्षीराजाय होम फट् स्वाहा देम खेम वाम खेम दम खम तममुगनामनाशत्रुं नाश्य ॐ स्लिं पशुहुं फट् द्रण एव हुं फट् छिद्रमाश्रय स्वाहा सर्वज्ञ ॐ ह्रीं खें खां ख दृणे हुं फट् सर्वदां सर्वनिष्ठां सकलभयङ्करं त्वरा त्वरूपं हिरण्यं याजेतं तवमाभेधं परिहारं मिहतेष्टिं मां य क्रियाभिं श्रीं शम्भोथ वकला वयं शिलां कुलाशां करधानवक्ष स्थल यस्यां प्राणप्राणप्रथेशां द्रुतग्रहां घनपरिघं क्रे क्रेशां पूर्वप्रयदुं ॐ नमो भगवते पठवान् अल भैरवायज्ज्वलज्ज्वल वैरिकुल दह दह ठ ठ सर्वशत्रो मुच्छाढनं खुरुं खुरुं हुं फट् स्वा सर्वज्ञ सर्वज्ञ ॐ ह्रीं खां खां फं दृणे हुं फट् ॐ खें खां द्रां द्रां ह्रां फट् सर्वशत्रुं संहारणाय शर्वशालुपाय कलकलघ्नारुद्राय पक्षिराजाय हुं फट् स्वाहां ह्रीं धें कें वं कें धं खं तममुक्त नाम नाम शत्रुनाशय ॐ श्लें पशु हों फट् दृणये वद्धां फट् तं शीघ्रं नाशय स्वाहा सर्वज्ञ ॐ ह्रीं खां कें फं द्रुणे हों फट् देश्मां क् क्षो खो, क्षोणयां क्षोणयां वयं वयं हि तवपदध्यानाधिदे पापकृत्याकृत्या विकृतमुक्ता मुक्त्या कुलापथे केल केलयावध्रं मूर्ते तृणं त्वत्पादं पद्मं प्रमृद्धं पर शूनं थूढं खण्डगां स देशीं पातु या यं पुरामदीं कुलशं कालपाशग्रवदं ॐ नमो भगवते वठवानल भैरवायज्ज्वलज्ज्वल वैरीकुलं दक्ष दक्ष वर्म वर्म ठ ठ सर्वशत्रुमुच्चारणं कुरुं कुरुं हुं फट् सर्वज्ञ ॐ ह्रीं खें खें फं दृणे हुं फट् ॐं खें घां द्रां द्रां हं हुं फट् सर्वश ॐें खां सम्रां हुं फट् सर्वशत्रों संहरणाय शर्वशालुवायां कलाङ्गिनरुद्रायां पक्षिराजाय हुं फट् स्वाहां ह्रीं धें खें वं खें धं खं त्वमुकं शत्रुं ना था नाश्य ॐ श्लीं पशु हुं फट् द्राण एवं हुं फट् स्थं छिद्रं नाश्य स्वाहा सर्वज्ञ ॐ ह्रीं खें खें, खें। फं दृणे हं फट् भीम शालुवेशयम् शालुवेशयां प्राणदाभयहरं प्रतिजिग्दु मर्ददां याञ्चे हे चास्यां वर्म प्रशा प्रशामानि मिहादे स्वच्छयां स्वमूर्धे त्वम त्वमेवाश्रुम् त्वं दयाष्टखं नाकविधं लधं ग्रीव जिह्वोदस् दिहोदरस्य प्राणया त्वं प्राण प्रयाणं प्रकटित हृदयास्थायुरलभयेतेष्टां ॐ नमो भगवते वड वनाथल भैरवायज्ज्वलज्ज्वल वैरिकुलं दह दह वर्म वर्मठ ठ सर्वशत्रुमुच्छाडनं खुरुं खुरुं हुं फट् सर्वज्ञ ॐ ह्रीं खें खें फं दृणे हुं फट् ॐ खें खां द्रां द्रां ह्रां ह्रां फट् सर्वशत्रुं संहारणाय शरभशालुवाय कल गिनरुद्ध्राय पक्षिराजाय हुं फट् स्वाहां ह्रीं देके वहें दुःखस्त्वमुघं नमानां शत्रु नाशय ॐ श्लें पशु हुं फट् द्रवां हुं फट् स्त्वं शीघ्रं नाशय स्वाहा सर्वज्ञ ॐ ह्रीं खें खें, खें फ दृणे हुं फट् त्रे शूलं ते करघ्रशिलं मुसलं दधामृतं वत्याभिधयां यथा यथा रियुत्थं त्रिध त्रिदशां विदढादुतं रक्ता चाधिं सधा दुष्टवां योधन् ए ज्वा महिलां सुरघन्दश्रुं नन्दन्त्वं नानाभूत व्यथालपूर्वं पिबाध्वं तथाखिलं प्रीतसितं प्रमात् ॐ नमो भगवते वढवानल अल वैरीकुम दहद वर्म वर्म ठ सर्वशत्रुमुच्च्च्चाड़नमु खुर हुम फट सर्वज्ञा ओम ह्री खेम खेम फम दृण हुम फट ओं खेम खा द्रा द्रा हुम फट सर्वशत्रु संहाराय सर्वशरभाय कालिंगद्रय पक्षिराजा हुम फट् स्वाहाँ ह्रीं धेघी वंशी धैग्वाद शत्रुनाशय ओं श्लीं पशु हु फट द्राणयेव हुं फट् शीघ्रं नाश्य स्वाहा सर्वज्ञ ॐ ह्रीं खें खें, खें फं दृणे हुं फट् अल् अल्पं दृधरं बहुं प्रकिटितं विना मच्चाडं कदण्डं मुक्थभायष्णाधेव्यैं शीतलं थ वष्णों बीजं कलहसं तस्य प्रणादं परवंशदं त्वधीयां भयवरुक्तं पश्यामि ये मां फरिहासदिं सथा <Sess> दहधिमध्यादं हदो ॐ नमो भगवते वढवानाय भैरवायज्ज्वलज्ज्वल दह दह वर्म वर्म वर्मठ नमो भगवते वढावनाय भैरवाय ज्ज्ज्वलज्ज्वल वैरिकुलं दह् दह, दह वर्म वर्म ठाठ वर्मठ सर्वशत्रोमुच्चाडनाच्च गुरुं कुरुं हुं फट् स्वाहां ॐ ह्रीं खें खें फं दृढहस्तं फट् इदे निष् एं प्रदास्तुतं निशाखं शिवभावमनोप्तसरं प्रतिदिनं दशवारं दिनात्रयं जपा निग्रहदारुणां सप्तघं इतिं गृहाबेजं परं रिपुं नाशनं मरुवार्थं वासनं मङ्गलातं जय सुधीं इदं श्रीं आकाश